जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः तनः परषदति दुर्गाणि विश्वानवेव सिन्धुन्दुरितात्यग्निः तामग्निवरना तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वे बहुला न उर्वे भवातो कायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्नना वा दुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणाणोऽस्माकं बोध्यविता तनूनां पृतनजितकुं सहमानमुग्रमग्निगुं हुवेम परमात् सदस्तात् तनः परषदति दुर्गाणि विश्वशामद्देवो अतिदुरितात्यग्निः प्रत्नोषे कमेड्यो अध्वरेषु सनाच होत नव्यश्च सत्सि त्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।